ಶ್ರೀ ಹಯಗ್ರೀವಾಷ್ಟೋತ್ತರಶತನಾಮಸ್ತೋತ್ರम् ಶೃಣ್ವಂತು ಋಷಯಃ ಸರ್ವೇ ಹಯಸ್ಯಾಷ್ಟೋತ್ತರಂ ಶತಂ ಹಯಗ್ರೀವೋ ಮಹಾವಿಷ್ಣುಃ ಕೇಶವೋ ಮಧುಸೂದನಃ ಗೋವಿಂದಃ ಪುಂಡರೀಕಾಕ್ಷೋ ವಿಷ್ಣುರ್ವಿಶ್ವಂಭರೋ ಹರಿಃ ಆದಿತ್ಯಃ ಸರ್ವವಾಗೀಶಃ ಸರ್ವಾಧಾರಃ ಸನಾತನಃ ನಿರಾಧಾರೋ ನಿರಾಕಾರೋ ನಿರೀಶೋ ನಿರುಪದ್ರವಃ ನಿರಂಜನೋ ನಿಷ್ಕಲಂಕೋ ನಿತ್ಯತೃಪ್ತೋ ನಿರಾಮಯಃ ಚಿದಾನಂದಮಯಃ ಸಾಕ್ಷಿ ಶರಣ್ಯಃ ಸರ್ವದಾಯಕಃ ಶ್ರೀಮಾನ್ ಲೋಕತ್ರಯಾಧೀಶಃ ಶಿವಃ ಸಾರಸ್ವತಪ್ರದಃ ವೇದೋದ್ಧರ್ತಾ ವೇದನಿಧಿರ್ವೇದವೇದ್ಯಃ ಪ್ರಭೂತ್ತಮಃ ಪೂರ್ಣಃ ಪೂರಯಿತಾ ಪುಣ್ಯಃ ಪುಣ್ಯಕೀರ್ತಿಃ ಪರಾತ್ಪರಃ ಪರಮಾತ್ಮಾ ಪರಜ್ಯೋತಿಃ ಪರೇಶಃ ಪಾರಗಃ ಪರಃ ಸರ್ವವೇದಾತ್ಮಕೋ ವಿದ್ವಾನ್ ವೇದವೇದಾಂತಪಾರಗಃ ಸಕಲೋಪನಿಷದ್ವೇದ್ಯೋ ನಿಷ್ಕಲಃ ಸರ್ವಶಾಸ್ತ್ರಕೃತ್ ಅಕ್ಷಮಾಲಾ ಜ್ಞಾನಮುದ್ರಾ ಯುಕ್ತಹಸ್ತೋ ವರಪ್ರದಃ ಪುರಾಣಃ ಪುರುಷಶ್ರೇಷ್ಠಃ ಶರಣ್ಯಃ ಪರಮೇಶ್ವರಃ ಶಾಂತೋ ದಾಂತೋ ಜಿತಕ್ರೋಧೋ ಜಿತಾಮಿತ್ರೋ ಜಗನ್ಮಯಃ ಜನ್ಮ ಮೃತ್ಯುಹರೋ ಜೀವೋ ಜಯದೋ ಜಾಡ್ಯನಾಶನಃ ಜಪಪ್ರಿಯೋ ಜಪಸ್ತುತ್ಯೋ ಜಾಪಕಪ್ರಿಯಕೃತ್ ಪ್ರಭುಃ ವಿಮಲೋ ವಿಶ್ವರೂಪಶ್ಚ ವಿಶ್ವಗೋಪ್ತಾ ವಿಧಿಸ್ತುತಃ ವಿಧೀಂದ್ರಶಿವಸಂಸ್ತುತ್ಯಃ ಶಾಂತಿದಃ ಕ್ಷಾಂತಿಪಾರಗಃ ಶ್ರೇಯಪ್ರದಃ ಶ್ರುತಿಮಯಃ ಶ್ರೇಯಸಾಂಪತಿರೀಶ್ವರಃ ಅಚ್ಯುತೋऽನन्तರೂಪಶ್ಚ ಪ್ರಾಣದಃ ಪೃಥಿವೀಪತಿಃ ಅವ್ಯಕ್ತೋ ವ್ಯಕ್ತರೂಪಶ್ಚ ಸರ್ವಸಾಕ್ಷೀತಮೋಹರಃ ಅಜ್ಞಾನನಾಶಕೋ ಜ್ಞಾನಿ ಪೂರ್ಣಚಂದ್ರಸಮಪ್ರಭಃ ಜ್ಞಾನದೋ ವಾಕ್ಪತಿರ್ಯೋಗೀ ಯೋಗೀಶಃ ಸರ್ವಕಾಮದಃ ಮಹಾಯೋಗೀ ಮಹಾಮೌನಿ ಮೌನೀಶಃ ಶ್ರೇಯಸಾಂಪತಿಃ ಹಂಸಃ ಪರಮಹಂಸಶ್ಚ ವಿಶ್ವಗೋಪ್ತಾ ವಿರಾಟ್ ಸ್ವರಾಟ್ ಶುದ್ಧಸ್ಫಟಿಕಸಂಕಾಶೋ ಜಟಾಮಂಡಲಸಂಯುತಃ ಆದಿಮಧ್ಯಾಂತರಹಿತಃ ಸರ್ವವಾಗೀಶ್ವರೇಶ್ವರಃ ನಾಮ್ನಾಮಷ್ಟೋತ್ತರಶತಂ ಹಯಗ್ರೀವಸ್ಯ ಯಃ ಪಠೇತ್ ವೇದವೇದಾಂಗ ವೇದಾಂತಶಾಸ್ತ್ರಾಣಾಂ ಪಾರಗಃ ಕವಿಃ ವಾಚಸ್ಪತಿಸಮೋ ಬುದ್ಧ್ಯಾ ಸರ್ವವಿದ್ಯಾ ವಿಶಾರದಃ ಮಹದೈಶ್ವರ್ಯಮಾಸಾದ್ಯ ಕಲತ್ರಾಣಿ ಚ ಪುತ್ರಕಾನ್ ಅವಾಪ್ಯ ಸಕಲಾನ್ ಭೋಗಾನ್ ಅಂತೆ ಹರಿಪದಂ ವ್ರಜೇತ್ ಇತಿ ಪರಾಶರಪುರಾಣೇ ಅಗಸ್ತ್ಯನಾರದ ಸಂವಾದೆ ಹಯಗ್ರೀವಾಷ್ಟೋತ್ತರಶತನಾಮಸ್ತೋತ್ರಂ ಸಂಪೂರ್ಣಂ. ಶ್ರೀ ಹಯಗ್ರೀವಾಷ್ಟೋತ್ತರಶತನಾಮಸ್ತೋತ್ರಂ ಶೃಣ್ವಂತು ಋಷಯಃ ಸರ್ವೇ ಹಯಸ್ಯಾಷ್ಟೋತ್ತರಂ ಶತಂ ಹಯಗ್ರೀವೋ ಮಹಾವಿಷ್ಣುಃ ಕೇಶವೋ ಮಧುಸೂದನಃ ಗೋವಿಂದಃ ಪುಂಡರೀಕಾಕ್ಷೋ ವಿಷ್ಣುರ್ವಿಶ್ವಂಭರೋ ಹರಿಃ ಆದಿತ್ಯಃ ಸರ್ವವಾಗೀಶಃ ಸರ್ವಾಧಾರಃ ಸನಾತನಃ ನಿರಾಧಾರೋ ನಿರಾಕಾರೋ ನಿರೀಶೋ ನಿರುಪದ್ರವಃ ನಿರಂಜನೋ ನಿಷ್ಕಲಂಕೋ ನಿತ್ಯತೃಪ್ತೋ ನಿರಾಮಯಃ
चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशः पारगः परः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत् अक्षमालाज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतम् हयग्रीवस्य यः पठेत् वेदवेदाङ्गवेदान्तशास्त्राणाम् पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः आदित्यः सर्ववागीशः सर्वाधारः सनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशः पारगः परः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत्
अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतं हयग्रीवस्य यः पठेत् वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः आदित्यः सर्ववागीशः सर्वाधारः सनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णपूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशपारगः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत् अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः
श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतम् हयग्रीवस्य यः पठेत् वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः आदित्यः सर्ववागीशः सर्वाधारः सनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशः पारगः परः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत् अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः
आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतं हयग्रीवस्य यः पठेत् वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः आदित्यः सर्ववागीशः सर्वाधारः सनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशः पारगः परः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत् अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतं हयग्रीवस्य यः पठेत् वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।
श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः। गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः। आदित्यः सर्ववागीशः सर्वाधारः सनातनः। निराधारो निराकारो निरीशो निरुपद्रवः। निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः। चिदानन्दमयः साक्षी शरण्यः सर्वदायकः। श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः। वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः। पूर्णपूरयिता पुण्यः पुण्यकीर्तिः परात्परः। परमात्मा परज्योतिः परेशः पारगः परः। सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः। सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत्। अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः। पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः। शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः। जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः। जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः। विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः। विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः। श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः। अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः। अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः। अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः। ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः। महायोगी महामौनी मौनीशः श्रेयसाम्पतिः। हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट्। शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः। आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः। नाम्नामष्टोत्तरशतं हयग्रीवस्य यः पठेत्। वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः। वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः। महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान्। अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत्। इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः। गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः। आदित्यः सर्ववागीशः सर्वाधारः सनातनः। निराधारो निराकारो निरीशो निरुपद्रवः। निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः।
चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशः पारगः परः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत् अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतं हयग्रीवस्य यः पठेत् वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः आदित्यः सर्ववागीशः सर्वाधारः सनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशः पारगः परः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत्
अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्म मृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत् प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतम् हयग्रीवस्य यः पठेत् वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः आदित्यः सर्ववागीशः सर्वाधारः सनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशः पारगः परः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत् अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्म मृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत् प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः
श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतं हयग्रीवस्य यः पठेत् वेदवेदाङ्गवेदान्तशास्त्राणां पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री हयग्रीवाष्टोत्तरशतनामस्तोत्रम्। शृण्वन्तु ऋषयः सर्वे हयस्याष्टोत्तरं शतम्। हयग्रीवो महाविष्णुः केशवो मधुसूदनः गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः आदित्यः सर्ववागीशः सर्वाधारः सनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कलङ्को नित्यतृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतप्रदः वेदोद्धर्ता वेदनिधिर्वेदवेद्यः प्रभूत्तमः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिः परात्परः परमात्मा परज्योतिः परेशः पारगः परः सर्ववेदात्मको विद्वान् वेदवेदान्तपारगः सकलोपनिषद्वेद्यो निष्कलः सर्वशास्त्रकृत् अक्षमाला ज्ञानमुद्रा युक्तहस्तो वरप्रदः पुराणः पुरुषश्रेष्ठः शरण्यः परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्ममृत्युहरो जीवो जयदो जाड्यनाशनः जपप्रियो जपस्तुत्यो जापकप्रियकृत्प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्रशिवसंस्तुत्यः शान्तिदः क्षान्तिपारगः श्रेयप्रदः श्रुतिमयः श्रेयसाम्पतिरीश्वरः अच्युतोऽनन्तरूपश्च प्राणदः पृथिवीपतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षीतमोहरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानदो वाक्पतिर्योगी योगीशः सर्वकामदः महायोगी महामौनी मौनीशः श्रेयसाम्पतिः हंसः परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्काशो जटामण्डलसंयुतः
आदिमध्यान्तरहितः सर्ववागीश्वरेश्वरः नाम्नामष्टोत्तरशतम् हयग्रीवस्य यः पठेत् वेदान्तशास्त्राणाम् पारगः कविः वाचस्पतिसमो बुद्ध्या सर्वविद्याविशारदः महदैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगान् अन्ते हरिपदं व्रजेत् इति पराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।